नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्च अज्ञानतं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। योगेन चित्तस्य पदेन वाचां बलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। वृत्तौ भाष्ये तथा धातुनाम पारायणादिषु विप्रकीर्णस्य तन्त्रस्य क्रियते सारसङ्ग्रहः। इष्टिपसङ्ख्यानवती शुद्धगणा विवृतगूढसूत्रार्थ व्युत्पन्नरूपसिद्धिः वृत्तिरियं काशिका नाम। व्याकरणस्य शरीरं परिनिष्ठितशास्त्रकृत्यमेतावत् शिष्टः परिकरबन्धः क्रियते अस्य ग्रन्थकारेण। अस्तु, तावत्पर्यन्तं शास्त्रस्य आदिमं सूत्रं वृद्धिरादैच् इति सूत्रमधिकृत्य तत्र वृत्तौ तत्सूत्रविषयकं विचारादिकं सर्वं विमर्श्य इदानीं द्वितीयं सूत्रं पश्यामः, यत्र अदेङ्गुणः इति सूत्रस्य स्वरूपम्। इदम् अष्टाध्यायी सूत्रपाठमध्ये द्वितीयं सूत्रम् अदेङ्गुणः इति सूत्रम्। इदं सूत्रं वस्तुस्थित्या यदि पश्यामश्चेत् तत्र शुद्धरूपेण संज्ञासूत्रं। तर्हि इतः पूर्वतनं सूत्रं यदासीत् वृद्धिरादेचति तत् संज्ञासूत्रं नास्ति वा इति चेत् संज्ञासूत्रं तदपि अस्ति, परन्तु संज्ञासूत्रस्य यद् स्वरूपम् अपेक्षितम् आसीत् तत् तथा नासीत् तत्र वृद्धिरादेचित्यस्य। अत्र तावत् अदेङ्गुणः इत्यत्र संज्ञासूत्रस्य यत् स्वरूपम् अपेक्षितं लोके यथा विवक्षितं वर्तते तत् तथैव अत्र सूत्रकारेण सूत्रितं वर्तते। किम् इति चेत् अत्र अदेङ् इति संज्ञावाचकं पदं, गुणः इति संज्ञावाचकं पदं। संज्ञिनम् उद्दिश्य संज्ञा विधीयते लोके। एवमेव खलु जातस्य हि पुरुषस्य जातस्य हि शिशोः नामकरणं क्रियते। पूर्वं नामकरणं, तदनन्तरं शिशोः प्रादुर्भावः अथवा शिशोः जन्म इति तथा नास्ति खलु। यथा नामकरणादिषु स्थितस्य संज्ञिनः संज्ञाकरणं नामकरणं यथा क्रियते, एवमेव अत्रापि अदेङ् इति संज्ञिपदं निर्दिश्य तदनन्तरं संज्ञापदं संज्ञाबोधकं पदं गुणः इति पदं निर्दिशति। सूत्रं पश्यामः। आं महोदय, दृश्यते। इदानीम् अदेङ्गुणः इति सूत्रम्। अत्र गुणः इति संज्ञावाचकं पदम्, अतः गुणशब्दः संज्ञात्वेन विधीयते इति सूत्रार्थः वर्ण्यते वृत्तिकारेण। गुणशब्दः संज्ञावाचकः, गुणः इति यत् पदम् अस्ति तत् संज्ञावाचकं पदं। तर्हि संज्ञी इति चेत् अदेङ्, अदेङ् इति संज्ञावाचकं पदम्। एवं च गुणशब्दः संज्ञात्वेन विधीयते केषां? प्रत्येकम् अदेङ्गाम्। हकारस्य, एकारस्य, ओकारस्य च किं भवति? गुणः इति संज्ञा भवति। किं सामान्येन तद्भावितानाम् अतद्भावितानां वा इति चेत् आं सत्यम्, उभयेषाम्, उभयोरपि, क्षम्यताम्, उभयोरपि तद्भावितानाम् अतद्भावितानाम् अत्र उभयेषाम् इत्यर्थः, उभयेषामपि तद्भावितानाम् अतद्भावितानाम् अत्र गुणः इति संज्ञा क्रियते। अ इति ह्रस्वस्य अकारस्य गुणः इति संज्ञा, ए इति दीर्घस्य एकारस्य गुणः इति संज्ञा, एवं ओ इति दीर्घस्य ओकारस्य गुणः इति संज्ञा इति एवं सूत्रस्य अर्थः। यत्र यत्र गुणः गुणो भवति अथवा गुणे परतः इति यत्र उच्चारयामः तत्र तत्र सर्वत्र अस्य सूत्रस्य उपस्थानं द्रष्टव्यम्। उदाहरणार्थं मिदेर्गुणः इति सूत्रम्, अथवा आद्गुणः, आद्गुणः इति सूत्रं पश्यामः। सूर्यः अथवा सूर्य प्लस् उदय, सूर्योदयः इत्यत्र
अवर्णात् अचिपरे पूर्वपरयोः स्थाने किं भवति? गुण एकादेशो भवति इति उच्यते। अकार उकारयोः स्थाने सूर्य उदय इति अकार उकारयोः स्थाने गुणः एकादेशो भवति इत्यत्र स्थानेन्तरतमः इति नियमात् गुणसंज्ञकः ओकारः भवति। सूर्य उ सूर्योदयः इति सूर्योदयः इत्यत्र गंगा प्लस उदकं गंगोदकम् इत्यादिषु च सर्वत्र यत्र यत्र गुणः भवति इति पश्यामः तत्र तत्र सर्वत्र अदेङ् गुणः इति सूत्रस्य उपस्थितिं मन्तव्यम्। एवमेव इदं सूत्रं संज्ञासूत्रं यदस्ति संज्ञासूत्रं किमर्थं प्रवृत्तम् इति चेत् विधिसूत्रस्य उपकारकार्थम् उपकरणं नाम उपकारः विधिसूत्रस्य उपकारः यथा स्यात् विधिसूत्रम् उपोद्बलयितुम् इदं सूत्रं प्रवृत्तं। नाम तत्र षड्विधं सूत्रम् इत्युक्तं खलु। सूत्रं यदस्ति तत्र षड्विधं भवति। संज्ञासूत्रं, परिभाषासूत्रं, विधिसूत्रं, नियमसूत्रम्, अतिदेशसूत्रम्, अधिकारसूत्रम्, अन्यत् नियमसूत्रम् इति। एवं च एतेषु तत्र प्रधानं सूत्रं किं? किं सूत्रं प्रधानं किञ्च अप्रधानम् इति चेत् विधिसूत्रं प्रधानं भवति। अपरं सर्वं तावत् विधिसूत्रस्य सहायार्थं विरचितं सूत्रं भवति। एवम् अतः इदं संज्ञासूत्रस्य अस्य संज्ञासूत्रस्य स्वतन्त्रं प्रयोजनं नास्ति। अस्य संज्ञासूत्रस्य विधिसूत्रेण एकवाक्यता यदा भवति तदा एव संज्ञासूत्रस्य सार्थकता भवति। विधिसूत्रेण एकवाक्यता इत्युक्ते को अर्थः? यदा पश्यामः विधिसूत्रं पश्यन्तु। एकं विधिसूत्रम् उदाहरन्तु। आद्गुणः अवर्णादच परे गुणः भवति इति उच्यते। गुणः इति उक्तं। गुणः इति शब्दस्य श्रवणमात्रेण इदं सूत्रं तत्र धावति। संज्ञासूत्रं किं भवति? विधिसूत्रेण एकवाक्यताम् अभजते। एकवाक्यतां लब्ध्वा किं भवति? अवर्णात् अचिपरे गुणः इत्युक्ते अकार एकार ओकाराः भवन्ति इति। एवं रूपेण विधिसूत्रेण सह संज्ञासूत्रस्य एकवाक्यता भवति। तदा अस्य सार्थक्यं भवति। एवं संज्ञासूत्रस्य विधिसूत्रेण एकवाक्यतायां सत्य प्रयोजनं भवति। अत्र यत् तपरकरणम् उक्तम् अवगतं वा? सूत्रार्थः अवगतो वा? अ ए ओ इति एतेषां वर्णानां गुणः इति संज्ञा भवति। तस्य प्रयोजनम् अग्रे पश्यामः। अत्र तपरकरणम् अत् एङ् इति तपरकरणं मध्ये कृतमस्ति। अत् एङ् अदेङ् इति। अत्र तपरकरणस्य किं वृद्धिरादेच् इत्यत्र यथा उत्तरार्थम् अथवा एजर्थम् ऐदर्थम् इत्युक्तम् एवम् अत्रापि येङर्थं वा अथवा अकारार्थं वा इति चेत् उभयार्थं सर्वार्थं। तपरकरणं तु इह सर्वार्थं क्रियते इत्युक्ते अकारस्यापि कृते क्रियते एकार ओकारयोः च कृतेपि क्रियते। एवं च अत् इति अकारः ह्रस्वः, एकारः दीर्घः, ओकारः दीर्घः इति एतेषां त्रयाणां गुणः इति संज्ञा भवति। एतेषां सवर्णानाम् अतत्कालिकानां दीर्घाणां प्लुतानाम् आकाराणाम् अथवा प्लुतानाम् एकार ओकाराणां ग्रहणम् अस्मिन् सूत्रे नास्ति। केवलस्य दीर्घस्य एकारस्य, केवलस्य दीर्घस्य ओकारस्य एवं केवलस्य ह्रस्वस्य अकारस्य च गुणः इति संज्ञा भवति। तत् कथं सिद्धं? तपरकरणस्य सर्वार्थम् इति यथा अङ्गीकुर्मः तदा एतत् सर्वं सिद्ध्यति। तपरकरणं सर्वार्थं कदा सिद्ध्यति? कदा सिद्ध्यति? तपरकरणस्य अकारे अपि प्रयोजनं तस्य, एङ् विषये अपि तस्य प्रयोजनं कदा भवति? मध्ये अस्ति त इति तपर तस्य समास विग्रहः तपरस्य भवति। तत्
कालपरः तपरस्तत्कालस्य हा तपरस्तत्कालस्य तस्य समासस्य इत्यत्र विग्रहः द्विधा क्रियते। एकः ओ तावत् बहुव्रीहि। क्रियते द्विधा क्रियते तत्र। एकः प्रकारः बहुव्रीहिसमासः। यदा बहुव्रीहिसमासः तदा तपरकरणं कस्य? तः परः यस्मात् सः। सः कः? अकारः। अकारः। अतः अकारोऽपि तपरः। तादपि परः तपरः। तकारात् परः कः? एकारः ओकारः च। एङ्। एङ् इति प्रत्याहारः। एङ् प्रत्याहारोऽपि तपरः, अकारोऽपि तपरः। एवं च तपरकरणं यदस्ति तत्र बहुव्रीहिसमासाश्रयेण अकारस्यापि तपरकरणं, पञ्चमी तत्पुरुषसमासस्य आश्रयेण प्रत्याहारस्यापि तपरकरणम्। एवं सर्वार्थं तपरकरणम्। अकारस्य कृते अपि तपरकरणं क्रियते, एङर्थमपि। अवगतं वा? तपरस्तत्कालस्य इत्यत्र तपरः इति शब्दस्य द्विविध समासस्य आश्रयणेन एतदुभयं सिद्ध्यति। अवगतं वा? इदानीम् अस्य प्रयोजनानि पश्यामः। उदाहरणानि किं किम्? नाम यत् संज्ञाकरणं कृतं, किमर्थं संज्ञा क्रियते? तस्य प्रयोजनं यथा स्यात्। इदानीम् एकस्य बालकस्य यदि कश्चन नामकरणं क्रियते, तस्य किं प्रयोजनं भवति? नामकरणस्य तस्य नाम उच्चार्य यत्र कमपि कार्यं कुर्यात्। रमेशः इति नामकरणं कृतं यस्य कस्यचित् बालकस्य। रमेशः आगच्छतु, रमेशः इदं खादतु, रमेशः पठतु इति एवं वक्तव्ये तस्य नामकरणस्य सार्थक्यं भवति। नो चेत् तस्य किमपि सार्थकता नास्ति, नामकरणस्य किमपि प्रयोजनं नास्ति। एवं च गुणः इति संज्ञा कृता वर्तते, तस्य किमपि प्रयोजनं स्यात्। तं पश्यामः। किमिति? तरिता इति एकम् उदाहरणं। तरिता तरिता इति तृप्लवनसन्तरणयोः इति धातुः। तृप्लवनं सन्तरणं। प्लवनम् इत्युक्ते आकाशगमनम्, उड्डयनम् इत्यर्थः। एवं सन्तरणं। सन्तरणम् इत्युक्ते अतिक्राम्यते। न, सन्तरणम् इत्युक्ते यथा जले स्विम्मिङ्ग् तद् सन्तरणम्। आकाशे गमनं तत् प्लवनम्, उड्डयनं। खग इव खग इव प्लवनं तत् तरणम्। एवमेव सन्तरणं तत् जलविषये। जले यथा बाहुभ्यां तरति जनः, सः सन्तरणं। तत् सन्तरणं भवति। तत् सन्तरणं, प्लवनं सन्तरणम् इति एतदुभयमपि तृ इति धातोः अर्थः। तृप्लवनसन्तरणयोः इति धातोः ण्वुल् त्रिचौ इति सूत्रम् अस्ति। धातोः इत्यधिकारे ण्वुल् त्रिचौ, ण्वुल् प्रत्ययः तृच् प्रत्ययश्च भवतः इति कृत्वा तृच् प्रत्ययः कृतः। धातोः तृच् प्रत्ययः। अयं तृच् प्रत्ययः कस्मिन् अर्थे भवति? कर्तृर्थे। यः करोति सः तृच्। केन सूत्रेण एवं तृच् प्रत्ययः कर्तरि भवति इति? कर्तरि कृत्। साधु। कृत् संज्ञा केन सूत्रेण? कृदतिङ्। वेरि गुड्। तिङ् भिन्नाः ये धात्वधिकारे विहिताः तिङ् भिन्नाः प्रत्ययाः सन्ति, ते सर्वे कृत्संज्ञकाः। एते कृत्संज्ञकाः प्रत्ययाः प्रायेण कर्तरि एव भवन्ति। तत्र अपवादाः केचन सन्ति, विहाय प्रायेण सर्वे अपि कृत्प्रत्ययाः कर्तरि कृत् इति सामान्यं सूत्रम्। अतः कर्तरि भवति। नाम तरिता इत्यस्य को अर्थः? तरणकर्ता इत्यर्थः। अयं तरिता इत्यस्य को अर्थः? अयं तरणकर्ता इत्यर्थः। तृच् इति अस्ति। अनन्तरं किं भवति? अस्य तृ इत्यस्य अङ्गसंज्ञा भवति। भवति वा? यस्मात् प्रत्ययविधिः तदादिप्रत्ययङ्गम् इति अङ्गसंज्ञा क्रियते। अङ्गसंज्ञायां सत्यं किं भवति? अङ्गस्य इत्यस्मिन् अधिकारे अस्माकं प्रवेशः भवति। अङ्गाधिकारे
प्रविष्टाः वयं। तत्र सार्वधातुकार्धधातुकयोः इति सूत्रम्। को अर्थः अस्य सार्वधातुकार्धधातुकयोः इति सूत्रस्य को अर्थः? यदि परे सार्वधातुक अर्धधातुक प्रत्यय अस्ति चेत् तस्य गुणः भवति। तस्य कस्य? अर्धधातुकस्य धातोः अङ्गस्य इगन्तस्य इगन्तस्य इगन्ताङ्गस्य। सम्यक्। इदानीम् इगन्तम् अङ्गमस्ति वा? ऋ इति अस्ति। तृ इति इगन्तम् अङ्गमस्ति। अस्य इगन्तस्य अङ्गस्य अत्र तृच् इति सार्वधातुकं वा अर्धधातुकं वा? इदं तृच् अस्ति अर्धधातुक। केन सूत्रेण? किञ्चित् सार्वधातुकं शेषम् अर्धधातुकं शेष। आम्। एवं च तृच् प्रत्ययः अर्धधातुकसंज्ञकः, तस्मिन् परे तृ इति ऋकारस्य गुणः भवति। ऋवर्णस्य अण् प्रसज्यमानः किं भवति? रपरसन् प्रवर्तते, उरण्रपरः। इदानीं तृ इति ऋकारस्य गुणः भवति इत्युक्तौ कः गुणः? इदं सूत्रं प्रवृत्तं भवति, अदें गुणः। इदं संज्ञासूत्रं तत्र गत्वा सार्थक्यं भजते। केवलस्य संज्ञासूत्रस्य किमपि प्रयोजनं नास्ति। यत्र गुणो भवति इति यदा वाक्यं भवति तत्र इदं सूत्रम् उपस्थितं भवति। सार्वधातुकार्धधातुकयोः इति सूत्रं दृष्ट्वा तत्र गत्वा इदं सूत्रं सार्थक्यं भजते। संज्ञासूत्रं तत्र गत्वा सार्थक्यं भजते। कथम्? इदानीं गुणो भवति इत्युक्तं, गुणः कः इति चेत् अकारः, एकारः, ओकारः इति एते गुणसंज्ञकाः। एतेषु कः स्यात् गुणः इति चेत् अकारः, अन्तरतमः। कथम् अन्तरतमः भवति? उरण्रपरः इत्यस्य साहाय्येन। अण् प्रसज्यमानः रपरः सन् प्रवर्तते इति वचनात् ऋवर्णस्य स्थाने अण् वर्णाः के सन्ति? अत्र गुणसंज्ञकाः अ, ए, ओ इति त्रयः वर्णाः। तेषु अण् वर्णः कः? अकारः, ह्रस्वः अकारः। अकारः अण् वर्णः। एकार ओकारो अण्वर्णो वा? न स्तः। अतः अण् प्रसज्यमानः रपरः भवति इति वचनात् अकारः एव अर् भवति। एकार ओकारौ एर् ओर् इति न भवतः। अण्वर्णः प्रसज्यमानानां मध्ये, प्रसक्तानां मध्ये यः अण्वर्णो भवति सः रपरः भवति। प्रसक्तिवेलायामेव रपरः भवति। एवं च गुणसंज्ञकः कः इदानीम् इति चेत् अर्, ए, ओ इति। ऋवर्णस्य विषये गुणः कः इति चेत् अर्, ए, ओ इति। एवं स्थिते इदानीं स्थाने अन्तरतमः इति वचनात् अन्तरतमः कः इति चेत् मूर्धास्थानिकस्य ऋ वर्णस्य दीर्घस्य ऋकारस्य रेफः मूर्धास्थानिकः अर् अस्ति इति कारणेन अन्तरतमः इति कृत्वा अर् आदेशो भवति। तर् तृच् इति भवति। पुनः आर्धधातुकं प्रत्ययः खलु, अयं प्रत्ययः आर्धधातुकसंज्ञकः तृच् तृ। अयं वलादिरपि अस्ति तृ। अतः तस्य आर्धधातुकस्य इड् वलादेः इति सूत्रेण इडागमोऽपि भवति। तर् इट् तृच् इति अस्ति। इट् इति टकारस्य लोपः भवति, तरितृ इति भवति। तरितृ अस्य तरितृ इति शब्दस्य कृदन्तस्य प्रातिपदिकम् इति संज्ञा कर्तुं शक्यते। केन सूत्रेण? कृत्तद्धितसमासश्च। कृदन्तमस्ति इदम् इति कृत्वा कृत् प्रत्ययः अन्ते अस्ति, अतः कृदन्तम् इदं पदम्। अतः कृदन्तत्वात् तस्य प्रातिपदिकम् इति संज्ञा। प्रातिपदिकत्वात् सुबुत्पत्तिः। तरितृसु इति स्थितिः। तरितृसु इति स्थितौ किं भवति? ऋदुशनस्पुरदं सो नेहसां च इति सूत्रेण अत्र अनङ् इति आदेशः भवति। इदं सूत्रं कुत्र अस्ति? ऋदुशनस् स्मर्यते वा? षष्ठाध्यायस्य चतुर्थे पादे वर्तते। अष्टाध्यायीं पश्यन्तु एकवारं। षष्ठाध्यायस्य चतुर्थे पादे 6.4 विंशतिसूत्रात् पूर्वमेव अस्ति। 7.1
1494 ऋदुषणस्पुरम्। ओ क्षम्यतां क्षम्यतां, हाँ हाँ सम्यक् 7194 हाँ हाँ, सप्तमाध्यायस्य प्रथमपादे, हाँ क्षम्यतां क्षम्यतां, सप्तमाध्यायस्य प्रथमपादे, हाँ चतुर्नवतितमं सूत्रं, हाँ, 94 लब्धं वा सर्वेषां कृते? आं महोदय। हाँ, तत्र अस्य सूत्रस्य पूर्वम्, अस्मात् सूत्रात् पूर्वं किमस्ति? अनङ्सौ इति स्यात्, अस्ति वा? आम्। अनङ्सौ, सु इत्यस्य सप्तमी विभक्तिः सौ। सौ परतः किं भवति? अनङ् इति आदेशः भवति। अस्य अनुवृत्तिः उत्तरत्रापि अस्ति। अनङ्गसौ इत्यस्य सम्पूर्णस्य अनुवृत्तिः ऋदुशनस्फुरतं सोनेहसां च इत्यस्मिन् सूत्रेपि वर्तते। सौ परतः केषां केषाम् अनङ् इति आदेशः भवति? ऋत्, उशनस् इति एतेषां सर्वेषां ऋदुशनस्फुरतं सोनेहसाम् एतेषां सर्वेषां शब्दानाम् अङ्गानां किं भवति? अनङ् इति आदेशः भवति। इदानीं ऋत् इत्युक्ते ऋकारान्तम् अङ्गम् अथवा ऋकारान्तस्य अङ्गस्य किं भवति? अनङ् इति आदेशः भवति। ऋकारान्तस्य स्थाने अनङ् इति आदेशः, अयम् अनङ्गादेशः एकाच आदेशः अस्ति वा? एकल् रूपः आदेशः अस्ति वा? अनेकाल् अस्ति वा? अनेकाल्त्वात् सर्वादेशः प्राप्तः, अनेकाल्शित् सर्वस्य इति। परन्तु तं बाधित्वा किं भवति? अनङ् ङित् अस्ति इति कारणेन ङिच्च इति अन्त्यस्य ऋकारस्य स्थाने अनङ्ग आदेशः भवति। ऋकारः कः? तरितृ इत्यत्र ऋकारः वर्तते, तस्य तरितृ इति अन्ते विद्यमानस्य ऋकारस्य अनङ् इति आदेशः भवति। तरित् अनङ्। महोदय, अनेकांशित् सर्वस्य इत्यस्य अपवाद नाम इति बाधयित्वा किं सूत्रम् आगच्छति? ङिच्च ङिच्च ङिच्च। आम् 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 आम्। अयम् अनङ् ङिद् अस्ति, ङकारः इत् अस्ति अस्य, अतः ङित्वात् सर्वादेशं बाधित्वा अन्त्यस्य एव स्थाने भवति। ङिदादेशः अन्त्यस्य एव भवति, न तु सर्वस्य स्थाने। एवं च तरितृ इति ऋकारस्य ऋ इति ऋकारस्य स्थाने अनङ् इति आदेशः। इदानीं तरितन् सु इति स्थितिः। तरितन् सु। इदानीम् अप्तृन्तृच् स्वस्त्रनप्तृनेष्टृत्वष्टृक्षत्रुहोतृ प्रशास्तॄणाम् इति सूत्रम्। इदं सूत्रं कुत्र अस्ति? षष्ठाध्यायस्य चतुर्थे पादे वर्तते इदं सूत्रम्, अप्तृन्तृच् इति सूत्रम्। पश्यन्तु एकवारं। 6-4 विंशतिसूत्रात् पूर्वम् इदं विवक्षितमासीत् मया। लब्धं वा? 11 is it? 6-4-11? 6-4-11। तत्र नोपधायाः इति सूत्रं वर्तते अस्मात् पूर्वं। 7th one। न उपधायाः। उपरि अङ्गस्य इति वर्तते वा? आदिमं सूत्रं, फस्ट् सूत्रम्, अस्य पादस्य प्रथमं सूत्रम् अङ्गस्य हलः नामी। अस्य कुत्र षष्ठाध्यायस्य तृतीये पादे ढलोपे पूर्वस्य दीर्घोणः इति सूत्रं वर्तते। किञ्चित् पूर्वं गन्तव्यं। 6311। तत्र तस्मात् सूत्रात् दीर्घः इति अनुवर्तते। तस्मात् सूत्रात् दीर्घः इति अनुवर्तते। इदानीं किं किमस्ति? अप् तृन् तृच् इति त्रिच् परतः अथवा त्रिनन्तानां किं भवति? नान्तस्य उपधायाः दीर्घः भवति। नान्तस्य उपधायाः किं भवति? दीर्घः भवति। कदा भवति?
नोपधायाः इत्यस्य अनन्तरम् एकं सूत्रं वर्तते, पश्यन्तु किमिति। अष्टमं सूत्रं, सर्वनामस्थाने च असम्बुद्धौ इति सूत्रम्। सम्बुद्धिभिन्न सर्वनामस्थाने परे, सम्बुद्धिभिन्ने सर्वनामस्थाने परे नान्तस्य उपधायाः किं भवति? दीर्घो भवति। इदानीं नान्तमङ्गमस्ति वा? तरितन् इति अस्ति। तरितन्, तरितन् इदं त्रिजन्तमपि अस्ति वा? आम्, त्रिच्। त्रिजन्तम् अस्ति, त्रिजन्तम् अस्ति। त्रिजन्तस्य नान्तस्य किं भवति? अङ्गस्य उपधायाः। उपधा इत्युक्ते अलो अन्त्यात् पूर्व उपधा, नकारात् पूर्ववर्ती योऽयम् अकारः, तस्य किं भवति? दीर्घः भवति। कदा भवति? सर्वनामस्थाने परतः। सु इति सर्वनामस्थानमस्ति वा? आम्, अस्ति। सर्वनामस्थाने परतः त्रिजन्तस्य नान्तस्य उपधायाः किं भवति? दीर्घो भवति। तरितान् सु इति स्थितिः। तदनन्तरं किं किं भवति? संयोगान्तस्य लोपः। अस्य सम्पूर्णस्य पदम् इति संज्ञा अस्ति वा? सुप्तिङन्तं पदम्। पदसंज्ञायां सत्यां किं भवति? संयोगान्तस्य लोपः इति कृत्वा सकारस्य लोपः भवति। संयोगः कुत्र कुत्र अस्ति? नकारस्य सकारस्य च संयोगः वर्तते। तरितान् सु इति स्थितिः। सु इत्यस्य उकारः एवमेव प्रदर्शितः, वस्तुतः तत्र सु इति हलन्तः भवति। नकारस्य सकारस्य च संयोगः, पदान्ते विद्यमानस्य संयोगस्य लोपः भवति। संयोगान्तस्य पदस्य लोपः भवति, सकारस्य लोपः जातः। तदनन्तरं नकारस्य च पुनः लोपो भवति। केन सूत्रेण? न लोपः प्रातिपदिकान्तस्य, प्रातिपदिकान्तस्य नकारस्य लोपः भवति। अवगतं वा? तरिता इति रूपम्। अत्र गुणसंज्ञा या अस्ति सा कुत्र प्रवर्तते? सार्वधातुकार्धातुकयोः इति विधिसूत्रे। विधिसूत्रम् अथवा विधिसूत्रं पूरयितुम् इदं सूत्रं प्रवृत्तं भवति। कः गुणः इति प्रश्ने अदें गुणः। एवं चेता, चयनकर्ता चेता, स्तोता, नेता, यः नयति सः नेता, नयनं करोति सः नेता। एवं चेता, स्तोता, नेता, होता, पोता इति सर्वाण्यपि उदाहरणानि। अवगतं वा? अत्र किं कृतं? ऋ इत्यस्य स्थाने गुणः भवति इति कृत्वा अर् आदेशः कृतः। चेता इत्यत्र ची इति धातुः, तस्य इकारस्य स्थाने एकारः विहितः। ष्टुयि स्तुतौ इति धातुः, तत्र उकारस्य स्थाने ओकारः विहितः। एवं च संज्ञया भाविताः एताः। एते वर्णाः ये सन्ति संज्ञया भाविताः सन्ति खलु? अतः एते तद्भाविताः। तद्भावितानाम् एतद् उदाहरणम्। एतानि उदाहरणानि तद्भावितानाम्। अवगतं वा? अवगतम्। ऋ इत्यस्य स्थाने अर् भवति, गुणो भवति इति कृत्वा संज्ञया अकारः भाव्यते। संज्ञया इकारस्य स्थाने एकारः भाव्यते। संज्ञया उकारस्य स्थाने ओकारः भाव्यते। एवं च तद्भाविताः। इदानीम् अतद्भावितानामपि उदाहरणं पश्यामः। उदाहरणार्थं पठन्ति। पठन्ति इत्युक्तौ अत्यन्तं सुलभं, सर्वे कर्तुं प्रभवन्ति। पठ इति धातुः पठव्यक्तायां वाचि इति। लट्लकारः प्रथमपुरुषः, तत्र बहुवचनं। पठ शप् झि इति स्थितिः। अस्य झकारस्य झोन्तः इति सूत्रेण अन्तादेशः क्रियते। झ इति झकारस्य स्थाने अन्तादेशः, इकारः तथैव तिष्ठति। पठ अ अन्ति इति स्थितिः। तदनन्तरम् अकार अकारयोर्मध्ये अतो गुणे इति एकादेशः प्रवर्तते। अतो गुणे किं करोति?
अतः इति पञ्चमी। अतः उत्तरस्य गुणे परतः अतः उत्तरस्य गुणसंज्ञकवर्णः परतः किं भवति? पूर्वपरयोः स्थाने पूर्वपरयोः पर एकादेशः, पर एकादेशः, पररूपम् एकादेशः भवति। एवञ्च अत्र विधानं गुणं नास्ति, नाम यद् विधीयते तद् गुणः नास्ति। गुणस्य विधानं नास्ति, पररूपस्य विधानं, परन्तु अत्र गुणसंज्ञकः वर्णः अपेक्षितः खलु। विधानम् अतो गुणे इति सूत्रेण गुणस्य विधानं नास्ति, अत्र तु पररूपस्य विधानं भवति। परन्तु पररूपस्य विधानम् अस्य सूत्रस्य उदाहरणं कथं भवति इति चेत् अत्र पररूपस्य कृते गुणसंज्ञकस्य वर्णस्य अपेक्षा वर्तते। अन्ति इत्यत्र अकारः गुणः भवति इति कृत्वा आगतः नास्ति, अन्त् इति आदेशः जातः तत्र। अत्र अकारः गुणसंज्ञकः कदा भवति इति चेत् अदेङ्गुणः इति सूत्रेण अतद्भावितानामपि स्वसंज्ञया न भावितानामपि अकारस्य अकार एकार ओकाराणां गुणसंज्ञा अस्ति खलु। अतः अत्र अस्य अकारस्यापि गुणसंज्ञा अस्ति इति कारणेन अन्ति इति अकारे परे अपि तस्य गुणसंज्ञक गुणरूपेण तस्य अङ्गीकारः अस्ति इति कारणेन गुणे परतः पररूप एकादेशो भवति इति पठन्ति इति इष्टसिद्धिर्भवति। अवगतं वा? अवगतम्। आम्। इदं कस्य उदाहरणम्? अतद्भावितस्य उदाहरणम्। अतद्भावितस्य अकारस्य उदाहरणं, तस्यापि गुणसंज्ञा अस्ति। अतद्भावितस्यापि अकारस्य गुणसंज्ञा अस्ति, अतः अतो गुणे इति सूत्रम् अत्र प्रवर्तते पठन्ति इत्यत्र। एवमेव जयन्ति इत्यापि। जयन्ति जि इति धातुः तस्य गुणो भवति जे जे अ अन्ति जे जयन्ति। एवमेव पचे डुपचः पाके इति धातुः, अस्य स्वरितेत् अस्ति, अयं धातुः स्वरितेत् अस्ति, अतः उभयपदी अयं धातुः। यदि अन्येषां कृते पचति तर्हि परस्मैपदम्, यदि स्वस्य कृते पचति तर्हि आत्मनेपदम्। एवं इदानीं पच् इति धातुः शप् प्रत्ययः, उत्तमपुरुष एकवचनम् इट्। त आतां झ तास् आथां ध्वम् इट् वहि महिम् इति इट् प्रत्ययः उत्तमपुरुषस्य एकवचनं। पच् शप् इट् इति स्थितिः। इदानीं किं भवति? इत आत्मनेपदानां टेरे इति सूत्रमस्ति। इति इकारस्य टित् लकारस्य यः टिभागः भवति तस्य किं भवति? एकारादेशः भवति। इ इति अस्य इकारस्य एकारादेशः भवति पितात्मनेपदानां टेरे। पच् अ ए इति भवति, पचे इति रूपम्, अतो गुणे इति पररूपं भवति। अत्रापि अतद्भावितस्य एकारस्य पित आत्मनेपदानां टेर् गुणः इति नोक्तं खलु। पित आत्मनेपदानां टेः स्थाने गुणः भवति इति नोक्तम्। पिता आत्मनेपदानां टेः स्थाने ए इत्येव उक्तम्। एकारस्य स्वरूपस्य उच्चारणं कृतम्, न तु गुणः इति गुणसंज्ञाद्वारा एकारस्य विधानं कृतम्। ए इति स्वरूपकथनादपि अस्य एकारस्य गुणसंज्ञा भवति। एकारविधानं नाम द्विधा कर्तुं शक्यते। गुणो भवति इति कृत्वा अपि एकारस्य विधानं कर्तुं शक्यते। साक्षात् एकारमेव उच्चार्य अयम् एकारः भवति अत्र इत्यपि एकारस्य विधानं कर्तुं शक्यते। सूत्रकारः किम् आश्रयति? साक्षात् एकारमेव उच्चारयति, अत्र एकारो भवति इति। तथा अपि एकारस्य गुणसंज्ञा भवति। अतद्भावितानामपि अकार एकार ओकाराणां गुणसंज्ञा अस्ति इति कारणे। पच् अ ए
अतो गुणे पररूपं पचे, अहं पचे। अवगतं वा? आम् महोदय। एतानि अस्य सूत्रस्य तत्र यथा वृद्धिरादेः इति सूत्रं यदा पश्यामः तत्र अस्य प्रदेशाः वर्णिताः। मृजेर्वृद्धिः, सिचवृद्धिः परस्मैपदेषु वृद्धिरेचि इति। एवमेव गुणसंज्ञायां सत्याम् अस्य प्रयोजनं कुत्र कुत्र भवति, गुणप्रदेशाः कुत्र सन्ति इति चेत् मिदेर्गुणः। मिदेर्गुणः अस्ति वा? कुत्र अस्ति मिदेर्गुणः? सप्तमाध्यायस्य तृतीये पादे वर्तते इदं सूत्रं मिदेर्गुणः इति। 7382। तत्र सारधातुकार्धातुकयोः पुगन्तलघूपधस्य एतत् सर्वं तत्रैव अस्ति। अष्टाध्यायमध्ये पश्यन्तु, तदेकं प्रकरणं वर्तते, गुणविधानं क्रियते तत्र। सर्वं तत्रैव वर्तते। सार्वधातुकार्धातुकयोः मिदेर्गुणः जुसि च इति सर्वं तत्रैव वर्तते। पुगन्तलघुपदस्य च आम् मिदेर्गुणः जुसि च सार्वधातुकार्धातुकयोः जागरो विचण्डलिङ्गित्सु पुगन्तलघूपधस्य च नाभ्यस्तस्याचिपिति सार्वधातुके भूसु भूस्तुङि इति एतावत्पर्यन्तं सर्वे तत्र गुणविधानं वर्तते। एवं बहुत्र वर्तते। कुत्र पर्यन्तं? भूस्तिङि पर्यन्तं। भूतो वृद्धिर्लुके इत्यतः ऊर्ध्वं वृद्धेः विधानं, पुनः गुणो प्रत्यय इत्युक्तम् अस्ति। एवं बहुत्र तत्र तत्र ह्रस्वस्य गुणः जसि च। अग्रे पुनः पश्यन्तु, ह्रस्वस्य गुणः इति लब्धं वा? तस्मिन्नेव पादे अग्रे वर्तते, किञ्चित् अग्रे 108। ह्रस्वस्य गुणः जसि च ऋतोङि सर्वनामस्थानयोः घेरिङ् इति एतावत्पर्यन्तं पुनः गुणस्य विधानं क्रियते। अत्र मण्डुकप्लुति अस्ति वा महोदय? न, साक्षात् गुणः इत्येव उक्तमस्ति। गुणः इत्येव उक्तमस्ति। एवं तत्र तत्र गुणस्य विधानं कृतम्। मध्ये कानिचन सूत्राणि विहाय अग्रे गुणः इति अनुभूतः, अतः मया उक्तम्। एवमेव तत्र साक्षात् गुणम् उच्चारयति, गुणशब्दम् उच्चारयति। स्वस्य गुणः इति अग्रेपि एतादृशो अङ्गिगुणः, गुणः गुणोऽर्थसंयोगाद्योः इति एवं कृत्वा यत्र यत्र गुणस्य विधानम् अपेक्षितं तत्र सर्वत्र गुणः भवति इति उक्तं। तत्र इदं तावत् प्रसिद्धं प्रकरणं मिदेर्गुणः इति। एवं च गुणप्रदेशाः अत्र द्रष्टव्याः, मिदेर्गुणः इत्येव आदयः। एतद् अवगतं वा? एतद् गुणविधायकं सूत्रम्। अस्य सूत्रात् अस्मात् सूत्रात् पूर्वं वृद्धिसंज्ञाविधायकं सूत्रमपि दृष्टं, वृद्धिरादेः च अदेङ् गुणः इति। एवं च एतत् संज्ञासूत्रद्वयम् उच्चार्य इदानीं सूत्रकारः चिन्तयति, इदं सूत्रं तु नाम संज्ञासूत्रम् अस्माभिः विरचितम्। इदानीं संज्ञासूत्रं कुत्र कुत्र प्रवर्तते? विधिसूत्रस्य उपकारकत्वात् विधिसूत्रेषु प्रवर्तते। इदं सूत्रं तत्र उपयुक्तं भवति। गुणसंज्ञाविधायकं सूत्रं, वृद्धिसंज्ञाविधायकं च सूत्रम्। इदानीं कुत्र कुत्र गुणः प्रविशति अथवा कस्य स्थाने गुणः आदिष्टो भवति, कस्य च स्थाने वृद्धेः आदेशः भवति इति मनसि सूत्रं विचार्य सूत्रकारः किं करोति? परिभाषासूत्रं रचयति। इदानीम् इको गुणवृद्धि इति सूत्रं, तत्र परिभाषासूत्रं रचयति। वृद्धिरादेः इति आदिमं सूत्रं, संज्ञासूत्रं, पुनः अदेङ् गुणः इति सूत्रम्। एतत् संज्ञाद्वयम् अधिकृत्य एकं परिभाषासूत्रमपि करोति। इदानीं परिभाषासूत्रस्य विषये किमपि वक्तव्यं। परिभाषासूत्रं यदस्ति तत् तस्य किमपि स्वतन्त्रं स्थानं न भवति, सर्वत्र गच्छति। यत्र यत्र तस्य अपेक्षा वर्तते तत्र सर्वत्र गच्छति। अधिकारसूत्रं दृष्टं स्यात्। अधिकारसूत्रस्य को अर्थः? एतावत्पर्यन्तं यत्र स्वरितत्वप्रतिज्ञानं वर्तते तत्पर्यन्तम् अस्य शब्दस्य अथवा अस्य सूत्रस्य वा अधिकारः वर्तते खलु? एवमेव
अतः ऊर्ध्वं न गच्छति, एवं खलु? उदाहरणार्थं प्रत्ययः इति अधिकारसूत्रम्, इत ऊर्ध्वं यानि अनुगमिष्यामः तत्र सर्वत्र सूत्रेषु किं भवति? प्रत्ययः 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 इति उपस्थितो भवति। कियत्पर्यन्तं? पञ्चमाध्यायस्य समाप्तिपर्यन्तं। कथं ज्ञातं? स्वरितत्वप्रतिज्ञानात्। स्वरितत्वं यत्र भवति तत्र अधिकारत्वं वेदितव्यं भवति। केन सूत्रेण? स्वरितेनाधिकारः इति सूत्रम्। अधिकारसूत्रस्य लक्षणं किं भवति इति चेत् तत्र स्वरितत्वं क्रियते। स्वरितगुणयुक्तं करोति सः सूत्रकारः, तं सूत्रं स्वरितगुणयुक्तं करोति। तेन अस्य सूत्रस्य कियत्पर्यन्तम् अधिकारः भवति इति तत्र स्वरितत्वप्रतिज्ञानात् तद्बलात् अस्माभिः अवगन्तुं शक्यते। एव एतावत्पर्यन्तम् अस्य सूत्रस्य अधिकारः इति। परन्तु परिभाषासूत्रम् इति विशिष्टं सूत्रमिदं किं करोति? यत्र यत्र अनियमः भवति तत्र तत्र इदं सूत्रं प्रविशति। तत्रापि अधिकारसूत्र जब एक सूत्र में स्वरित वर्ण होगा तो वो अधिकार सूत्र ऐसे बताए ना, स्वरितेन अधिकारः। तो प्रत्यय पर स्वरित वर्ण कोई भी अचवर्ण के लिए होना चाहिए ऐसा नहीं? उस सूत्र में प्रत्ययः इति सूत्रं, तस्मिन् सूत्रे क्वचित् स्वरितत्वं करोति। नाम प्र इत्यत्र वा यः इत्यत्र वा कुत्रापि स्वरितत्वं करोति सूत्रकारः, तस्य व्याख्यानं क्रियते। और कहाँ तक ये इसका अधिकार है, इसका व्याख्यान। अच्छा, वो व्याख्यान से ही मालूम पड़ेगा। व्याख्यान से क्योंकि उसका कोई अब उसको परंपरा से ही उसको समझना है। अधिकार सूत्रस्य कियत्पर्यन्तम् अस्य अधिकारः इति व्याख्यानादेव अवगन्तुं शक्यते। क्वचित् किं करोति सूत्रकारः, क्वचित् अन्यं पदम् उपस्थापयति। उदाहरणार्थं यथा गुणः इति प्रवृत्तं, गुणः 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 इति। यदा इष्टं नास्ति, तस्य प्रकरणस्य समाप्तिम् इच्छति, तत्र किं करोति सूत्रकारः? अन्यं प्रकरणं उपस्थापयति, वृद्धिः भवति इति वदति। इतः नाम गुणस्य प्रसंगे वृद्धेः विधानात् गुणस्य प्रसंगः समाप्तः इति। एवमपि अधिकारस्य नाम कियत्पर्यन्तमस्य अधिकारः इति ज्ञातुं शक्यते। क्वचित् प्रकरणान्तरं शास्ति, तेन अस्य अधिकारस्य समाप्तिः एतावत्पर्यन्तमेव अस्य अधिकारस्य व्याप्तिः इति अधिकारस्य व्याप्तिम् अङ्गीकर्तुम् अथवा अवगन्तुं शक्नुमः। परन्तु परिभाषासूत्रं यदस्ति, परिभाषासूत्रम् अत्र प्रविशति अत्र न प्रविशति इति कथं ज्ञायते इति चेत् लिङ्गं करोति, लिङ्गम् आसञ्जति सूत्रकारः। उदाहरणार्थं गुणो भवति, वृद्धिर्भवति इति स्वसंज्ञया वृद्धेः विधानम् अथवा गुणस्य विधानं करोति। तत्र इदं सूत्रं प्रवर्तते। कौमुदी वृत्तिः स्मर्यते वा? कौमुदी मध्ये इको गुणवृद्धि इति सूत्रस्य अर्थः स्मर्यते वा? वृत्तिं स्मरन्ति वा? न महोदय। गुणवृद्धि शब्दाभ्यां यत्र गुणवृद्धि विधीयेते तत्र इकः इति षष्ठ्यन्तं पदम् उपतिष्ठते इति कौमुदी मध्ये अस्य व्याख्यानं कृतम्, अस्य सूत्रस्य अर्थः कृतः। इत्युक्ते गुणवृद्धि शब्दाभ्यां गुणवृद्धेः विधानं कर्तव्यम्। नाम इत्युक्ते तद्भावितानां वृद्धिसंज्ञकानाम् अथवा गुणसंज्ञकानां विधानं भवेत्। वृद्धिसंज्ञया विधानं गुणसंज्ञया विधानं यदा भवति तत्र अस्यैव स्थाने भवतु नान्यस्य इति नियमनार्थम् इदं सूत्रं प्रवर्तते। अतः अस्य परिभाषासूत्रम् इत्युक्तम्। परिभाषा इत्युक्ते को अर्थः? इदानीं सूत्रकारः किं चिन्तयति? वृद्धिगुणसंज्ञे विधाय तद्विधिप्रदेशेषु
यत्र स्थानिनः नियमः नास्ति अथवा स्थानिनः अनियमः भवति तत्र स्थानिनियमार्थं परिभाषां सूत्रयति सूत्रकारः। कथं? परिभाषा सूत्रं। परिभाषा इत्यस्य को अर्थः? परितो भाषन्ते इति परिभाषा। परितः भाषन्ते। कस्य अथवा कं परितः भाषन्ते? विधिं परितः, विधिसूत्रं परितः भाषन्ते, नियमनं कुर्वन्ति। एवमेव भवतु विधिः इति। विधिः अन्यथा मास्तु, अत्र एवमेव भवतु इति परितः भाषन्ते, विधिं परितः भाषन्ते। अतः एताः परिभाषाः इत्युच्यते। इयं परिभाषा या अस्ति सा द्विविधा वर्तते। द्विविधा कथम् इति चेत् अर्थोपस्थापिका परिभाषा, पदोपस्थापिका परिभाषा इति। क्वचित् अनियमः भवति। कुत्र अनियमः भवति? अर्थे अनियमः भवति। अथवा व्यवस्थायां किं कर्तव्यं किम् अकर्तव्यम् इति कश्चन क्लेशः भवति। तत्र अनियमः प्रसक्तः। तम् अनियमं वारयितुम् इयं परिभाषा प्रवर्तते। तत् द्विधा प्रवर्तते। महोदय कृपया उदाहरणं वदामि। विप्रतिषेधे परं कार्यम् इति सूत्रम्। विप्रतिषेधे परं कार्यम् इत्यस्य किमपि उदाहरणं वक्तुं प्रभवन्ति वा? इदानीं सर्वनामस्थाने चासं स्वादिष्व सर्वनामस्थाने इति सूत्रम्। स्वादिषु असर्वनामस्थाने इति सूत्रम्। स्वादिष्व सर्वनामस्थाने को अर्थः अस्य? स्वादिषु भिन्न असर्वनामस्थाने, स्वादिषु तु इति आरभ्य कप् पर्यन्तं स्वादि, तेषु सर्वनामस्थानं वर्जयित्वा, सर्वनामस्थानम् इत्युक्ते सु औजस् अम् औट् इति एतं पञ्चकं वर्जयित्वा ये प्रत्ययाः भवन्ति तेषु परतः पूर्वस्य पदसंज्ञा भवति इति अर्थः। स्वादिषु असर्वनामस्थाने परतः पूर्वस्य पदम् इति संज्ञा भवति। तदनन्तरं यचिभम् इति सूत्रम्। येषु स्वादिषु सर्वनामस्थानभिन्नेषु यदि यकारादिः अथवा अजादिः प्रत्ययः भवति तर्हि पूर्वस्य भ इति संज्ञा भवति, भसंज्ञा भवति इति उच्यते। इदानीं टा इति प्रत्ययः वर्तते। तृतीयाविभक्तौ एकवचनं। टा इति प्रत्ययः वर्तते। टा इति प्रत्ययः अजादिः अस्ति वा? आम्। सर्वनामस्थानभिन्नः वर्तते वा? आम्। सर्वनामस्थानभिन्नः। स्वादिषु वर्तते वा? आम्। इदानीं टा इत्यस्मिन् परतः पूर्वस्य पदसंज्ञा कर्तव्यं वा, कर्तव्या वा, अथवा भसंज्ञा कर्तव्या वा? भसंज्ञा कर्तव्यं। कथं? किमर्थम्? आकडारादेका संज्ञा, एका संज्ञा भवति। एका का? पदसंज्ञा वा भसंज्ञा वा? विप्रतिषेधे परं कार्यम्। इदानीम् अनियमः प्राप्तः। एकः संज्ञा भवतु इति उक्तम्। आकडारात् एका संज्ञा इत्युक्तम्। का संज्ञा कर्तव्या अत्र? इदानीं सर्वनामस्थानभिन्न स्वादिः अस्ति इति कारणेन पूर्वस्य पदसंज्ञा कर्तव्या वा स्वादिश्व सर्वनामस्थाने इति सूत्रम् आश्रित्य, अथवा यचिभम् इति सूत्रम् आश्रित्य भसंज्ञा कर्तव्या वा इति अनियमः प्राप्तः। बहुत्र तादृशः अनियमः न भवति। कुतः? एकस्य अनेकसंज्ञाकरणात्। एकस्य शब्दस्य अनेकसंज्ञाः कर्तुं शक्यन्ते, परन्तु अत्र नियमः अस्ति। कः? आकडारात् एका संज्ञा, एकां संज्ञां कुर्वन्तु, अनेकां न इति नियमः वर्तते। यदि एका संज्ञा कर्तव्या तर्हि का कर्तव्या? अत्र पदसंज्ञा वा भसंज्ञा वा? अत्र इदं सूत्रं प्रविशति। किमिति? विप्रतिषेधे परं कार्यम्। यदि विप्रतिषेधश्चेत् भवति तर्हि परं यदस्ति तं कुर्वन्तु, पूर्वं सूत्रं त्यजन्तु इति। अवगतं वा?
अत्र अर्थम् उपस्थापयतु। पररूपम् महोदय अर्थं स्पष्टता नास्ति। नास्ति वा? भवसंज्ञा पदसंज्ञा इति मम कृते स्पष्टता नास्ति महोदय। इदानीं पश्यन्तु। इदानीं टा इति प्रत्ययः वर्तते, तृतीया विभक्तौ एकवचनं टा। आं महोदय। अस्ति वा? इदं स्मर्यते वा? सु औजस् अम् औटिशस् टा। टा इति टा इति टकारः लुप्यते चुटु इति सूत्रेण, आकारः शिष्यते। इदानीम् अस्मिन् आकारे परतः पूर्वस्य यस्मात् शब्दात् अयं टा विभक्तिः टा प्रत्ययः विहितः तस्य प्रकृतेः किं कर्तव्यं? पदसंज्ञाकार्या वा अथवा भसंज्ञाकार्या वा इति। स्वादिषु असर्वनामस्थाने इति एकं सूत्रं। किं वदति इदं सूत्रं? स्वादिषु सर्वनामस्थानभिन्नेषु स्वादिषु सर्वनामस्थानमस्ति वा टा? नास्ति। कियत् पर्यन्तं सर्वनामस्थानं? सु औजस् अम् औट्। एतावत् पर्यन्तं सर्वनामस्थानम्। एतान् वर्जयित्वा, एतान् पञ्चप्रत्ययान् वर्जयित्वा अवशिष्टाः ये प्रत्ययाः सन्ति ते सर्वे असर्वनामस्थानिकाः, असर्वनामस्थानसंज्ञकाः। सर्वनामस्थानसंज्ञा एतेषां नास्ति। परन्तु एते स्वादयः, सु आदयः, स्वादयः, स्वादयः सर्वनामस्थानभिन्नाः। एषु परतः किं भवति? पूर्वस्य पदसंज्ञा भवति इत्युक्तम्। पूर्वं यदस्ति तस्य पदम् इति संज्ञा भवति इत्युक्तम्। तस्मिन्नेव प्रकरणे यचिभम् इति अपरं सूत्रम्। यचिभम् किं वदति? यदि स्वादिप्रत्ययः सर्वनामस्थानभिन्नस्वादिप्रत्ययः यदि यकारादिः अथवा अजादिप्रत्ययश्चेत् भवति तर्हि पूर्वस्य भसंज्ञा भवति इति उच्यते। इदानीं रामेण इति वर्तते, रामेण इति अस्ति पदं, रामेण इति कर्तव्यं। रामेण इति कर्तव्ये राम इति पदस्य, राम इति प्रातिपदिकं, क्षम्यतां, राम इति पदं, राम इति प्रातिपदिकस्य पदसंज्ञाकार्या वा अथवा भसंज्ञाकार्या वा इति प्रश्नः। किं प्रयोजनम् अपरम् अनन्तरं पश्यामः। इदानीं टा इति टा प्रत्यये परतः अथवा आकारे परतः पूर्वस्य पदसंज्ञा भवति वा अथवा भसंज्ञा भवति वा? उभयं कुर्वन्तु इति चेत् उभयं कर्तुं न शक्यते। कुतः? आकडारात् एका संज्ञा इति वर्तते। अष्टाध्यायी अस्ति वा? सर्वे अष्टाध्यायीं पश्यन्तु, ततः स्पष्टं भवति। प्रथमाध्यायस्य चतुर्थे पादे एतत् सर्वं वर्तते। प्रथमाध्यायस्य चतुर्थे पादे। आम्। तत्र कुत्र? 4:1 sorry, क्षम्यताम्। आकडारात् एका संज्ञा, आदिमं सूत्रं 141। तत्र कडाराः कर्मधारये इति एकं सूत्रं वर्तते। कुत्र अस्ति इदं सूत्रं? द्वितीयाध्यायस्य द्वितीये पादे वर्तते। अन्तिमं सूत्रं, द्वितीयपादस्य अन्तिमं सूत्रं 2:38। कडाराः कर्मधारये इति। लब्धं वा? आकडारादेका संज्ञा इति तत्सूत्रादारभ्य चतुर्थपादस्य आदिमसूत्रादारभ्य द्वितीयाध्यायस्य द्वितीयपादस्य चरमसूत्रपर्यन्तं आकडारात् इति अर्थः। एतावत् सूत्रं एतावत् सूत्रप्रपञ्चं यदस्ति तेषु एका एव संज्ञा भवति। एकस्य अनेकाः संज्ञाः न भवन्ति। एकस्य नाम एकशब्दस्य वा? एकस्य उद्दिष्टस्य संज्ञा, यस्य उद्दिश्य यम् उद्दिश्य संज्ञा विधीयते तत्र एका एव संज्ञा भवति तस्य। भवति वा? नाम अत्र पद तथा च भ संज्ञाद्वयं न भवति इति एतत् सूत्रं वदति। अस्मिन् अधिकारे अस्मिन् प्रकरणे आकडारात् इति प्रकरणे एका एव संज्ञा कर्तव्या, एकस्य अनेकाः संज्ञाः न इति।
एवम् इदानीं स्वादिषु असर्वनामस्थाने इति सूत्रम् आश्रित्य पूर्वस्य पदसंज्ञा कर्तव्यं वा पदसंज्ञा कार्या वा अथवा यचिभम् इति आश्रित्य भसंज्ञा कार्या वा एका एव संज्ञा भवति इति नियमः। संज्ञाद्वयं तु अत्र नैव समाविशति। तर्हि एका संज्ञा कर्तव्या चेत् का कर्तव्या? अत्र किं भवति? उभयोः विधानात् किं भवति? उभयं कुर्वन्तु, एकवारं पदसंज्ञां कुर्वन्तु, एकवारं भसंज्ञां कुर्वन्तु पर्यायेण इति पर्यायप्रसङ्गः प्राप्नोति खलु। इदानीं एकस्य पुरुषस्य कार्यद्वयं विधीयते इति मन्यामः। तत् कार्यम् एकत्र नास्ति, अन्यत्र अन्यत्र वर्तते। अम्बा वदति आपणं गच्छतु, तत्र किमपि वस्तु आनयतु इति अम्बा वदति। तदा तस्मिन्नेव समये पिता अपि वदति किमपि कार्यं पुत्रं, भो पुत्रक तत्र गच्छतु, तत्र अन्यत्र आफीस् मध्ये गच्छतु, कार्यालयं गच्छतु, तत्र अहम् आगच्छामि वा न आगच्छामि वा इति तं वदतु इति वदति। तत् उभयम् अन्यत्र अन्यत्र वर्तते। इदानीं किं कर्तव्यम्? अन्यत्र अन्यत्र लब्धावकाशः वा? नाम किं करोति अयं बालकः? चिन्तयति, एकदा वदन्ति, अम्बापि अस्मिन्नेव समये करोतु इति वदति, पितापि एवमेव वदति। तत् कार्यद्वयम् अन्यत्र अन्यत्र वर्तते। इदानीं मया किं कर्तव्यं? पर्यायेण गच्छामि इति वदति। एकवारम् अम्बया यदुक्तं तत् कार्यं करोमि, तदनन्तरं पित्रा यदुक्तं तत् करोमि इति वदति। पर्यायेण करोति, अथवा नैव करोति, अथवा पर्यायेण करोति, अथवा उभयोर्वचनं नैव उभयोर्वचनं न पालयति, अथवा पर्यायेण करोति। एकवारम् अम्बायाः, तदनन्तरं पितुश्च वचनं परिपालनं, पितुश्च वचनं पालयति। एवं च पर्यायप्रसङ्गः अथवा अप्रसङ्गः एव उभयोः। एवम् अनियमः प्राप्तः। भसंज्ञापि न भवति अथवा पदसंज्ञापि न भवति इति उभयोः अविधानम्, अथवा पर्यायेण द्वयोर्विधानम्। एकवारं पदसंज्ञा, तमाश्रित्य कार्याणि, अनन्तरं भसंज्ञा, भसंज्ञाश्रयाणि कार्याणि। यदा पदसंज्ञा तदा भसंज्ञाविधायकानि कार्याणि नास्ति, यदा भसंज्ञा तदा पदसंज्ञोपयोगी कार्याणि न भवन्ति। एवमेव पर्यायप्रसङ्गः एव अथवा अप्रसङ्गः उभयोः इति अनियमः प्राप्तः। तदा इदं गच्छति विप्रतिषेधे परं कार्यम्। आकडारादेका संज्ञा इत्यस्य सूत्रस्य अनन्तरं किमस्ति? विप्रतिषेधे परं कार्यं। विप्रतिषेधे परं कार्यम् 142। 2 किं वदति इदं सूत्रं? यदि विप्रतिषेधः भवति, एवं विरोधश्चेत् भवति, तर्हि किं कर्तव्यं? यत् परं सूत्रं वर्तते तत् कुर्वन्तु, तम् अङ्गीकुर्वन्तु, पूर्वं सूत्रं त्यजन्तु इति वदति। अत्र किम् उपस्थापयति? पररूपम् अर्थम् उपस्थापयति। पररूपम् अर्थं, भसंज्ञारूपम् अर्थम् उपस्थापयति, पदसंज्ञारूपम् अर्थं त्याजयति। अर्थोपस्थापिका इयं परिभाषा। पूर्वं कार्यं मा कुर्वन्तु, पूर्वोक्तं कार्यं मा कुर्वन्तु, अनन्तरोक्तं कार्यं कुर्वन्तु। विप्रतिषेधे परं कार्यं न तु पूर्वम् इति अर्थमुपस्थापयति। अवगतं वा? परिभाषाः एवं रूपाः भवन्ति। काचित् परिभाषाः एवमपि सन्ति, काचित् परिभाषाः एवमपि सन्ति याः पदमुपस्थापयन्ति। तत्र गत्वा एकं पदं तत्र स्थापयन्ति। उदाहरणार्थम् इदं सूत्रम्, इको गुणवृद्धि, एवमेव अचश्च इति। इदानीं पश्यन्तु, मिदेर्गुणः इति सूत्रं वर्तते वा? मिदेर्गुणः, मिद् इति अङ्गस्य गुणो भवति इति उच्यते। मिदेरङ्गस्य गुणो भवति। इदानीं मिदेः अङ्गस्य गुणः कुत्र भवेत्? मिदेः इति षष्ठी विभक्तिर्वर्तते, अङ्गस्य इति अनुवर्तते। मिदेः अङ्गस्य गुणो भवति इति उक्तं। मिदेः इति षष्ठी श्रवणात् का परिभाषा उपतिष्ठते? इदानीं षष्ठी स्थाने योगा।
षष्ठीस्थाने योग मिदेः स्थाने इति अवगतम्। मिदेः स्थाने गुणो भवति, मिदेः स्थाने गुणः भवति, परन्तु मकारस्य भवति वा इकारस्य भवति वा दकारस्य भवति, कुत्र भवति? मिदेः अङ्गस्य इति वचनात् पर्यायेण मकारस्य, पर्यायेण इकारस्य, पर्यायेण दकारस्य च स्यात्। अथवा अलोन्त्य परिभाषा अपि तत्र स्यात् उपस्थिता। मिदेः अङ्गस्य अन्त्यस्य स्थाने गुणो भवति इति। एवं वा? मिदेः अङ्गस्य अन्त्यस्य अलः स्थाने गुणो भवति, दकारस्य स्थाने गुणस्य प्रसक्तिर्भवति। मिद् इति धातुः, तस्य दकारस्य स्थाने गुणप्रसक्तिर्भवति। मिदेः इति केवलस्य षष्ठी श्रवणात्, षष्ठ्याः श्रवणात् किं भवति? पर्यायेण मकार इकार दकाराणाम् अलोन्त्य परिभाषायाः सम्भवात् केवलस्य दकारस्य स्थाने। एवम् अनियमः प्रसक्तः। कुत्र प्रसक्तव्यं, कुत्र इदं भवति इति चेत् तत्र गुणः भवति इति वचनात्। गुणः अस्ति, मिदेः गुणः इति गुणशब्दस्य श्रवणमात्रेण इदं सूत्रं गच्छति। तत्र किं करोति? मिदेः इकः इति एकं पदं तत्र उपस्थापयति। मिदेः इकः गुणः इति सूत्रमिदानीं। मिदेः इकः गुणः इति। इदानीं मिदेः इत्यस्य को अर्थः भवति? मिदेः इकः गुणः। मिद अंगस्य जो इक है, मिदेः अवयवभूतस्य इकः गुणः इति। मिदेः अवयवभूतस्य इकः गुणो भवति इति सूत्रार्थः भवति। एतत् कथं सिद्धम्? इदानीं मिदवयवस्य इकः इत्युक्ते कुत्र अस्ति इक् वर्णः? मित्, मित् इति मध्ये म परवर्ती इकारः। हाँ, अयम् अस्य इकारस्य इदानीं गुणः मेद्यति इति रूपम्। इधर अलोन्त्यस्य उस सूत्र से हमको एक्चुअली मालूम पड़ लास्ट अंतिम वर्ण में दकार का जो स्थान है उसमें दकार को गुण होने लगा था, जो इष्ट नहीं है। पर उसको जो इष्ट नहीं है, तो उसको बाध कर यहाँ पर क्या हो जाता है? इको गुण वृद्धि प्रसक्त। ठीक है, ठीक है। क्वचित् सार्वधातुक आर्धधातुकयोः इति सूत्रम्। सार्वधातुक आर्धधातुकयोः इति सूत्रं वर्तते। अस्य सूत्रस्य को अर्थः? सार्वधातुक आर्धधातुकयोः परयोः अङ्गस्य गुणः इति अर्थः। तत्र किम् अनुवर्तते? अङ्गस्य इति अनुवर्तते। अङ्गस्य गुणः भवति इति उक्तम्। अङ्गस्य गुणः भवति इति वचनमात्रेण इको गुणवृद्धिः इति गच्छति। तत्र इकः इति उपस्थापयति। इकः अङ्गस्य गुणो भवति। इकः अङ्गस्य गुणो भवति इत्यत्र नाम द्विधम् अर्थं कर्तुं शक्यते। इगन्तस्य अङ्गस्य अथवा अङ्गावयवस्य इकः इति उभयं कर्तुं शक्यते। अत्र इगन्तस्य अङ्गस्य इति सूत्रार्थः। इगन्तस्य अङ्गस्य गुणो भवति येन विधिः तदन्तस्य इति। येन विधिः तदन्तस्य। येन विशेषणेन विधिः विधीयते तदन्तस्य संज्ञा स्यात् इति कृत्वा किं भवति? इगन्तस्य अङ्गस्य गुणः। तत्र मिदेः इकः इत्यत्र येन विधिः तदन्तस्य इति नैव सम्भवति। कुतः? इगन्तं मित् इति अङ्गं नास्ति। मित् इति अङ्गम् इगन्तं नास्ति। असम्भवात् विशेषणं न भवति। तत् विशेषणं कुत्र भवति? यत्र सम्भवः वर्तते। यदि उदाहरणार्थं शृङ्गीशशः वक्तुं शक्यते वा? शृङ्गीशशः न, शृङ्गं नास्ति। शृङ्गं नास्ति तस्य। अतः असम्भवात् शृङ्गी इति तस्य विशेषणं न शक्यते कर्तुं। शृङ्गी कः भवति? गौः भवति। अयं गौः शृङ्गी वर्तते। कुतः?
शृङ्गाभावेऽपि तस्य दर्शनात् सशृङ्गस्यापि गोः दर्शनात्। क्वचित् गवां शृङ्गे न भवतः, क्वचित् भवति, क्वचित् च भवतः क्वचित् च न भवतः, अतः संभवति न च संभवति इति कृत्वा विशेषणं भवितुं शक्यते। यत्र तु सर्वथा संभवः नास्ति, शशानां शृङ्गसम्भवः सर्वथा नास्ति, तत्र शृङ्गीशशः इति वक्तुं न शक्यते। एवं मिद् इति धातुः दकारान्तः, इगन्तस्य मिदः इति वक्तुं शक्यते वा? इगन्तस्य मिदः इति वक्तुं शक्यते वा? न शक्यते। अतः येन विधिस्तदन्तस्य इति न संघट्य। तर्हि किं मिदेः अवयवभूतस्य इकः इति वक्तुं शक्यते। एतत् सर्वं कथं सिद्ध्यति? यदा इकः इति शब्दस्य उपस्थितिर्भवति। अत्र इकः इति अर्थस्य उपस्थितिः नास्ति, साक्षात् शब्दम् उपस्थापयति। इयं परिभाषा पदोपस्थापिका परिभाषा इति कथ्यते। यत्र परिभाषासूत्रं पदम् उपस्थापयति न तु अर्थं, तां परिभाषाम् अर्थोपस्थापिका परिभाषा इति उच्यते। अवगतं वा? पदम् उपस्थापिका, पदम् उपस्थापयति। एतत् सूत्रं किं करोति? नाम अधिकारसूत्रं कथं भवति? अङ्गस्य इति सूत्रं सार्वधातुक अर्धातुकयोः इति सूत्रे अस्ति वा? अस्ति? नास्ति। सूत्रं तु अन्यत्र अस्ति। तस्य अधिकारः वर्तते। अधिकारबलात् किं भवति? सार्वधातुकयोः सार्वधातुकार्धातुकयोः अङ्गस्य इति अर्थं कर्तुं शक्यते। कथं? सूत्रे तावत् अङ्गस्य इति पदं नास्ति, परम् अन्यत्र उक्तं पदम् अधिकारबलात् आगच्छति, अनुवृत्तिः इति वच्यते। परं परिभाषासूत्रमिदमस्ति, एतत् किं करोति? अधिकाररूपेण न गच्छति, परन्तु यत्र यत्र अस्य विषयः भवति, गुणः वृद्धिः इति विषयः भवति, तत्र इदं झटिति गच्छति, तत्र पदम् उपस्थापयति। इकः इति पदं स्वीकुर्वन्तु अत्र इति। ये जो सूत्र है इको गुण वृद्धि, ये अधिकार सूत्र जैसा नहीं है। अधिकार सूत्र का तो ये विषय है, यहाँ से यहाँ तक इसका विषय है, तो हर एक सूत्र में उस पद की अनुवृत्ति हम देखते हैं। परंतु परिभाषा सूत्रों में जो अर्थोपस्थापिक परिभाषा ना होकर जो शब्दोपस्थापिका परिभाषा है, वो शब्दोपस्थापिका परिभाषा क्या करती है? शब्दों को वहां पर उपस्थापित कर देती। लीजिए एक शब्द हमारे तरफ से लीजिए, इस शब्द के साथ अर्थ कीजिए। अंगस्य सार्वधातुकार्धातुकयोः गुणः, ये सुनकर ये परिभाषा जाती है, और वहां पर इकः ये पद भी ले लीजिए। इकः इस शब्द के साथ अर्थ कीजिए अभी। अब इकः अंगस्य गुणः भवति सार्वधातुक आर्धातुकयोः, दीर्घो भवति इति श्रवणमात्रेण अचः इति पदम् उपस्थापयति। अचश्च। अच वर्णों के स्थान में दीर्घ कीजिए, व्यंजनों के स्थान में न कीजिए। ये अज्वर्णाः सन्ति तेषां कुर्वन्तु दीर्घादि कार्याणि। ह्रस्वः दीर्घः प्लुतः इति यद् भवति तत् अचां मध्ये भवतु, अन्येषां मास्तु। अचां स्थाने भवतु, अन्येषां मास्तु इति षष्ठ्यन्तं पदम् उपस्थापयति। इदमपि मुख्यं। ये जो परिभाषा जाती है, ये इसे केवल इक इतना है उपस्थापित नहीं करती, वो इक का जो षष्ठ्यंत विभक्ति है, षष्ठी विभक्त्यंत शब्द है, उस पूरे षष्ठ्यंत को ही उपस्थापित कर देती। अतः तत्र कौमुदी मध्ये किमुक्तम्? इकः इति षष्ठ्यन्तं पदम् उपतिष्ठते। गुणवृद्धि शब्दाभ्यां यत्र गुणवृद्धि विधीयेते तत्र इकः इति षष्ठ्यन्तं पदम् उपतिष्ठते। अवगतं वा? ये पद को ही लेकर, विभक्त्यंत पद को लेकर उपस्थापित कर देते परिभाषा, तो इनको अर्थोपस्थापिका परिभाषा कहते हैं। सॉरी, शब्दोपस्थापिका परिभाषा, क्षम्यता, शब्दोपस्थापिका परिभाषा कहते हैं। तो ये जो परिभाषा है ये शब्दोपस्थापिका परिभाषा है। अर्थोपस्थापिका परिभाषा को भी आगे लाएंगे, इसको व्याख्यान करेंगे जब ये प्रसंग आएगा उसका, तो वहां पर अर्थोपस्थापन भी करेंगे। परंतु ये शब्दानुशासन है,
तो शब्दों का पहला जो पहला स्वरूप है शब्द शब्द रूप, तो उसको यहाँ पर व्याख्यान कर रहे हैं आगे। अवगतं वा? इको गुण वृद्धि इदं सूत्रं किमर्थम् अत्रैव उपन्यस्तम्, अन्यां परिभाषां किमर्थं न उपस्थापयति सूत्रकारः इति चेत् अन्याः परिभाषाः याः सन्ति बाहुल्येन ताः सर्वाः अर्थोपस्थापिकाः परिभाषाः। इदं शास्त्रं कीदृशं शास्त्रं? शब्दशास्त्रं, शब्दानुशासनम्। आदौ तावत् ध्वनिरूपं शब्दम् उपस्थापयति, अत्र यथा शब्दम् उपस्थापयति अर्थं न, तादृशं शब्दम् उपस्थापयेत् पूर्वम् इति तां परिभाषाम् आदौ वदति सूत्रकारः। इदम् एकं कारणम्, इको गुणवृद्धि इति परिभाषासूत्रस्य अत्र उपन्यासे इदम् एकं कारणम्। अपरं च कारणं किम्? इदं सूत्रं गुणवृद्धिविषयकम्। इयं परिभाषा या अस्ति अथवा इदं सूत्रं यदस्ति परिभाषासूत्रम्, अस्य विषयः कः? अस्य सूत्रस्य विषयः कः इति चेत् गुणवृद्धि, गुणः वृद्धिः इति। अतः यदा गुणस्य गुणसंज्ञा विधानं कृतं, वृद्धेः विधानं कृतं, तत्समनन्तरं किं चिन्तयति सूत्रकारः? इदमेव संज्ञाद्वयं यस्य विषयो भवति, नाम यस्य परिभाषायाः विषयो भवति, तां परिभाषाम् आदौ विवृण्मः इति कृत्वा तत्र आदौ अस्याः परिभाषायाः उपन्यासं करोति। इको गुणवृद्धि इति सूत्रस्य उपन्यासं करोति। न शृणोति, न श्रूयते वा? नाम गुणवृद्धिविधानं कृतं, गुणस्य विधानमपि कृतं, वृद्धेः विधानम् इत्युक्ते संज्ञाविधानं, संज्ञारूपं विधानम्। अकार एकार ओकाराणां गुणः इति संज्ञा भवति, आदैचां वृद्धिः इति संज्ञा भवति इति संज्ञाविधानं कृतं। वृद्धिसंज्ञाविधानं गुणसंज्ञाविधानं च कृतम्। इदानीं गुणवृद्धि संज्ञाद्वारा यत्र विधीयते तत्र इकः इति षष्ठ्यन्तं पदम् उपतिष्ठते इति अस्याः परिभाषायाः कः विषयः इति चेत् गुणवृद्धि विषयः। स्वसंज्ञया विधानमेव विषयः खलु? अतः इदं सूत्रम् अत्रैव उपन्यस्यति। अन्यत्रापि वक्तुं शक्यते, परिभाषायाः किमपि स्थानं नास्ति, अत्रैव वक्तव्यं तत्र न वक्तव्यम् इति किमपि नियमः नास्ति। परन्तु अत्रैव किमर्थं करोति इति चेत् इदानीमेव वृद्धिसंज्ञाविधानं कृतं, गुणसंज्ञाविधानं कृतम्, अतः संज्ञाद्वारा यः नियमः क्रियते, संज्ञामाश्रित्य यत्र नियमः क्रियते इको गुणवृद्धिः इति, तम् उपन्यस्यति, परिभाषाम् उपन्यस्यति। अवगतं वा? अवगतम्। अन्यच्च अस्मिन् शास्त्रे परिभाषाम् अधिकृत्य किञ्चित् वक्तुम् इच्छामि। अत्र परिभाषासूत्राणि यानि सन्ति, उदाहरणार्थम् इको गुणवृद्धि, अचश्च, विप्रतिषेधे परं कार्यं, षष्ठी स्थाने योग, स्थानेन्तरतमः इति एतानि सर्वाण्यपि सूत्राणि परिभाषासूत्राणि एव खलु? किम् एतावन्ति एव सूत्राणि सन्ति वा, इतोपि अन्यानि सन्ति वा परिभाषारूपाणि इति चेत् इतोपि अन्यानि सन्ति। सूत्ररूपेण नास्ति, तत् वाक्यरूपेण वर्तते। ताः परिभाषाः वाक्यरूपेण वर्तन्ते। ताः परिभाषाः वाचनिकाः। व्याख्यानतो विशेषप्रतिपत्तिः न हि सन्देहादलक्षणम् इति व्याख्यानं क्रियते। इयं परिभाषा अथवा इदं वाक्यरूपं परिभाषा तत्र अयुण् इति सूत्रस्य व्याख्यानावसरे पूर्वम् आगतं स्मर्यते चेत्, अत्र अकारः विवृतः प्रतिज्ञायते इति, कथं व्याख्यानतः इति तत्र स्मर्यते वा? अयम् अकारः विवृतः प्रतिज्ञायते अ इति सूत्रबलात् इति सर्वं तत्र व्याख्यानं कृतम्। एवमेव तत्र अणुदित्सवर्णस्य च प्रत्ययः इत्यत्र अन्यत्र अण् प्रत्याहारेण पूर्वस्य नकारस्य ग्रहणं कर्तव्यं वा अथवा परेण नकारेण प्रत्याहारः कर्तव्यो वा इति विषये तत्र
इयं परिभाषा व्याख्याता वर्तते। व्याख्यानतो विशेषप्रतिपत्तिः न हि सन्देहादलक्षणम् इति व्याख्यानं क्रियते। इदं वाचनिका, इयं परिभाषा वाचनिका, वचनात् इदं वक्तव्यम्, इदं न वक्तव्यम्, एवं भवति इति वक्तव्यम्, एवं न भवति इति वक्तव्यम् इति वाचनिकाः काचन परिभाषाः सन्ति। अन्याः परिभाषाः सन्ति, ताः ज्ञापकसिद्धाः परिभाषाः। आचार्यस्य व्यवहारः ज्ञापयति, व्यवहारेण ज्ञायते यत् आचार्यः एवं मन्यते, आचार्यस्य एवं मनसि विचारः वर्तते इति कृत्वा तत्र ज्ञापकसिद्धाः परिभाषाः काचन सन्ति। उदाहरणार्थम् असिद्धं बहिरङ्गम् अन्तरङ्गे इति। बहिरङ्गं कार्यं यद्भवति तद् असिद्धं भवति कदा? अन्तरङ्गे कार्ये कर्तव्ये इति। एतत् सर्वम् आचार्यस्य व्यवहारात् ज्ञायते, इदं स्वीकरोति आचार्यः एवं मन्यते इति कृत्वा। अन्याः न्यायसिद्धाः परिभाषाः सन्ति, लौकिकन्यायसिद्धाः, यथा कार्यमनुभवन् कार्ये निमित्तत्वेन नाश्रीयते इति। लोके इदानीं कश्चन पुरुषः वर्तते, सः किमस्ति, कन्विक्टेड् अस्ति, सः दोषी अस्ति। स यदि वदति अहमेव साक्षी अस्मि अस्य इति, तस्य साक्षित्वेन स्वीकारः कर्तुं शक्यते वा? एकः व्यक्तिः वर्तते, सः दोषी अस्ति इति कारणेन तं न्यायालयं सः न्यायालयं प्रविष्टः। आरोपी अस्ति अयम्, अस्य दोषस्य कर्ता अयम् इति कृत्वा अयं दोषी इति वदति। सः दोषी वदति न अहम् अस्य दोषस्य कर्ता नास्मि, मया एतद् अयं दोषः नैव कृतः इति सः वदति। साक्षी कः? भवता अयं दोषः न कृतः इत्यस्य कः साक्षी इति चेत्, यदि स एव दोषी अहमेव साक्षी अस्मि, अहमेव स्वयं वदामि न कृतं मया इति वदति चेत् तर्हि तत् साधु अस्ति वा? मन्यते वा? अङ्गीक्रियते वा? महोदय। एवमेव अयं दोषी अस्ति, निमित्त नाम अन्येन निमित्तेन कार्यं कर्तव्यं। कार्यं स्वयम् अनुभवन् अयमेव निमित्तोऽपि अस्ति इति वक्तुं न शक्यते। न्यायसिद्धः यत्र इग्वर्णस्य किमपि कार्यम् उच्यते इति मन्यामहे। इग्वर्णस्य कार्यं भवति कदा भवति? अच्परतः भवति इति मन्यामहे। अच्परतः इग्वर्णस्य कार्यं भवति। उदाहरणार्थम् इति अपि इत्यपि, इति प्लस् अपि इत्यपि यणादेशः क्रियते। इदानीम् इति इति एकमेव पदं वर्तते। इति इति एकमेव पदम्। अपि इति नास्ति, केवलम् इति इति एकं पदम्। इदानीम् इकारः इग्वर्णः अस्ति वा? स एव अच्परोऽपि अस्ति। अज्वर्णः कथमस्ति अत्र? अच्त्वमपि अस्ति अस्मिन्। इ इत्यस्य अच् संज्ञा अस्ति वा न वा? अस्ति। अतः अयमेव इकारः स्थानिरूपः अस्ति, अस्यैव निमित्तत्वमपि अस्ति इति कारणेन इकारस्य यणादेशः कर्तुं शक्यते वा? न महोदय, न। कुतः? कार्यम् अनुभवन् कार्ये निमित्तत्वेन न आश्रीयते। अयं स्वयं कार्यम् अनुभवति, इकारः यणादेशम् अनुभवति, अतः अस्य निमित्तत्वं नास्ति, अस्य स्थानित्वं भवति, न तु निमित्तत्वं। कथं सिद्धमिदम् इति चेत्, यथा लोके दृष्टान्तः अयं प्रदर्शितः। यथा अयं दोषी कश्चित् पुरुषः अहमेव साक्षी अस्मि, अस्य दोषस्य अकरणे अहमेव साक्षी अस्मि इति यदि वदति, तर्हि स यथा न अङ्गीक्रियते। एवमेव अत्रापि अहम् इग्वर्णः स्थानीभूतः अस्मि, एवमेव अज्वर्णः निमित्तभूतोऽपि अस्मि, कुर्वन्तु येणादेशम् इति वक्तुं न शक्यते। एवं न्यायसिद्धाः काचन परिभाषाः सन्ति। तां सर्वां तत्र सर्वेषामपि परिभाषाणां परिभाषात्वेन अङ्गीकारः क्रियते। इकोगुणवृद्धिः इति यथा परिभाषासूत्रं वर्तते, षष्ठीस्थाने योग इति
तस्मिन् इति निर्दिष्टे पूर्वस्य तस्माद् इत्युत्तरस्य इति यथा एतेषामपि परिभाषासूत्राणां एतेषां परिभाषात्वेन अङ्गीकारः यथा क्रियते एवं एतेषामपि व्याख्यानतो विशेषप्रतिपत्तिः असिद्धं बहिरङ्गमन्तरङ्गे कार्यम् अनुभवन् कार्ये इति एतेषामपि परिभाषात्वेन अङ्गीकारः क्रियते अस्मिन् शास्त्रे। व्याख्यानतः विशेषप्रतिपत्तिः एक बार फिर से यदि कश्चन सन्देहः भवति सूत्रस्य अध्ययनेन अथवा सूत्रस्य सञ्चारे अथवा सूत्रस्य अर्थावगतौ किमपि कश्चन सन्देहः भवति, सन्देहः अस्ति सूत्रस्य अध्ययनात् निस्सन्देहः भवेत्। सूत्रं तदर्थम् अधीयते, सूत्रं किमर्थम् अधीयते, शास्त्रं किमर्थम् अधीयते, सन्देहः अस्ति, सन्देहस्य निवारणार्थं शास्त्राध्ययनं क्रियते। यदि शास्त्राध्ययनेन पुनः सन्देहः एव भवति तर्हि शास्त्रं किमर्थम् इति चेत् तत्र यदि सन्देहः भवति चेत् विशेषप्रतिपत्तिः विशेषज्ञानं यदि नैव भवति चेत् केवलस्य सूत्रस्य श्रवणमात्रेण अथवा पठनमात्रेण तर्हि किं कर्तव्यं, व्याख्यानतः तत्र विशेषप्रतिपत्तिः कर्तव्या विशेषप्रतिपत्तिः। सन्देहः अस्ति इति कारणेन लक्षणम् अलक्षणम् इति न वक्तव्यं, लक्षणम् अप्रयोजकं लक्षणमिदं निरर्थकं व्यर्थमिदम् इति नैव वक्तव्यम् इति व्याख्यानं क्रियते। इदं वाचनिकम्, इदं वाक्यं वाचनिकं वर्तते, वाचनिका परिभाषा इयं। यत्र यत्र सन्देहः भवति तत्र तत्र व्याख्यानं तत्र कर्तव्यम्। यदि व्याख्यानमेव मार्गः चेत्, व्याख्यानात् अन्येपि यदि मार्गाः भवन्ति तर्हि ज्ञापकरूपाः न्यायसिद्धाश्च परिभाषां तत्र आश्रयितुं शक्यते। यत्र व्याख्यानमेव शरणं तत्र व्याख्यानमपि कर्तुं शक्यते। तस्यापि व्याख्यानतो विशेषप्रतिपत्तिः न हि सन्देहात् लक्षणम् इत्यपि परिभाषा। अवगतं वा? अस्तु, एतत् सर्वं मनसि निधाय परिभाषासूत्रं पश्यन्तु। अग्रिमकक्षां कुर्मः। तत्र तस्मिन् इको गुणवृद्धिः इति सूत्रम् इतोपि सम्यक् परिशीलयामः, कुत्र कुत्र भवति, कथम् अस्य सूत्रस्य सञ्चारः भवति इति सर्वम्। एवं च परिभाषाः त्रिप्रकारकाः भवन्ति, वाचनिकाः, ज्ञापकसिद्धाः, न्यायसिद्धाः इति। एवं सिद्ध्यन्ति परिभाषाः, परन्तु वस्तुस्थित्या तत्र परिभाषा तावत् द्विविधा वर्तते। अर्थोपस्थापिका वा भवति अथवा पदोपस्थापिका वा भवति। इको गुणवृद्धिः इति सूत्रं तावत् पदोपस्थापिका परिभाषा, एकं पदम् उपस्थापयति। तत् कथं भवति, कदा भवति, तस्य उपस्थापनेन अर्थः कथं भवति इति सर्वम् अग्रे पश्यामः। विरामः कर्तुं शक्यते वा? विरमामः। अस्तु, धन्यवादाः। राम राम महोदय। प्रश्नबिन्दुमपि अस्ति वा?